श्रवणाय महाराजाय नमः ऋषशैलाधिपदेव दैवतन्नः वृषभाद्रीश्वरेव दैवतन्नः हरिशैलाधिपदेव दैवतन्नः भगवान् वीरेन्द्रदेव दैवतन्नः श्री श्रीनिवासः परदैवतन्नः श्री श्रीनिवासः परमं धनं नः श्री श्रीनिवासः कुलदैवतन्नः श्री श्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः वयतु विजयता सर्वसाम्राज्यलक्ष्मीः श्रीर्वच्चस्वमायुष्यमारोग्यमावेदाक्षोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घायुः श्रियः कान्ताय कल्याणविधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं नमानं भवति शतायुः पुरुषश्वरेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धन्दरितात्यग्निः तावग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं मारयानव्योऽस्मान् हस्तिभिर्दुर्गाणि विश्वा ऊष्य पृथिवी बहुलान उर्वी भद्रः जातवेदस्सिन्धन्ननापादुरितादिपर्षि अग्ने त्रिलं मनसा तृणानोऽस्माकं भोज्यविदातनूनाः